प्राणवेडापरिहारस्तु गयानश्चेत्राहुवदुनि सदा दस्तका आगयाननित्याहुता आयङ्गौः प्रश्नश्चिमिदसन्मातर्मतः इतरञ्च प्रियन्तवः नमोऽस्तेभ्यः च प्रतिमनो ये अन्तरिक्षे देवतेभ्यः सर्वेभ्यः नमः देवता प्रत्यदेवता देवता सूर्यग्रहस्य नैऋत्यभागे सूर्पाकारमण्डले राहुके नमस्कारं करिष्यामि राहुगणप्रसादः चुक्किवेडापरिहारस्तु स्थापयामि पुण्यामि केतुं गृह्णन्न केतवेपेषु मदीयावेशे एषु विशुद्धजायिताः सचित्रचित्रं श्रियं तमस्मै चित्रक्षत्रं चित्रतमं योधां चन्द्रं जम्बुरवीरं बृहन्तं चन्द्रचन्द्राभिर्गृणते तदस्ता ब्रह्मा देवानां पदवी कवीनां विप्राणां वैष्णवमृगाणां सेनावृद्धानां सुतिर्वणानां सोमः पवित्र मत्ये देवनो केतुगणमावाहयामि स्थापयामि पूजयामि केतुगणगणेश नमस्कारं करोमि केतुगणमावाहयामि स्थापयामि पूजयामि आदित्यादि नवग्रहं मध्ये ब्रह्मानं लोकपालकमावाहयामि स्थापयामि पूजयामि ब्रह्मा देवानां पदवी कवीनां विप्राणां वैष्णवमृगाणां सेनावृद्धानां सुतिर्वणानां सोमः पवित्रमच्ये देवनो ब्रह्माणामावाहयामि प्रणोदेवी सरस्वती वाजेभिर्वाजनीवतिधीनां विद्येवतु सरस्वती सहितवाणी हिरण्यगर्भमावाहयामि कलसन्दकरक्षत्रविष्णुनमस्कारं सरस्वती सहितवाणी हिरण्यगर्भमावाहयामि स्थापयामि पूजयामि इदं विष्णुचक्रमे त्रेधानुदेवतं समूढमस्यवाङ्कुतले महाविष्णवे नमः विष्णुमावाहयामि सत्यमिवदतनापनं चतुर्धीरामनसावाचमकृतां अत्र सखाय सख्यानि जानते भद्रेशां लक्ष्मीर्निहिताधिवाच लक्ष्मीसहित लक्ष्मीनारायणमावाहयामि कलसन्दकरवेति लक्ष्मीनारायण नमस्कारं చేసుకుని लक्ष्मीनारायणमावाहयामि स्थापयामि पूजयामि ओम ब्रह्मादेवाय ओंगद्रुद्राय प्रचेतसे मीढुष्टमाय देविते ओजयमसन्तमं हृदय रुद्रमावाहयामि रुद्रपत्नीं गौरीमिमाय सलिलानि दक्षत्ये कपदे द्रुपदे सात्विपदे अष्टापदे नवपदे भूमिते गौरी सहित उमा महेश्वरमावाहयामि स्थापयामि पूजयामि पार्वती परमेश्वरमावाहयामि स्थापयामि पूजयामि हनुमत् सीताराम लक्ष्मण भरत शत्रुघ्न श्री सीतारामचंद्र स्वामी देवतामावाहयामि अलवेलु गंगा समेत श्री वेंकटेश्वर स्वामी देवतामावाहयामि वाणी लक्ष्मी गणपतिमावाहयामि దేవుడి పటం దగ్గర అక్షతలు వేసుకుంటారని సర్వేభ్యో దేవతాభ్యో నమః అసనీ దేవనరస్మాభిచక్షు పునః ప్రాణ కలశానికి నమస్కారం చేసుకోవడం కూడా అసనీ దేవనరస్మాభిచక్షు విహనో దేహి భోగస్యోత్పత్య మందిరమిత్ర మనోమతి मयि प्रणाम समाप प्राणाः देवयथा स्वानमुपैदेत्र भवावृतो भव सुमुखो भव सुप्रसन्नो भव पठन्ति सुप्रसन्नो भव स्थिरासनं गुरु मण्डपस्य सुदावाहितेभ्यः सर्वेभ्यः देवताभ्यः नमः इत्यावाहनं समर्पयामि नवरत्नखचितदिव्यसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तेषु अर्घ्यं समर्पयामि हस्तेषु समर्पयामि मुखे शुद्धा आचरणीयं समर्पयामि अथ मोदकेन स्नपयामि याः फलनीयाश्च पुष्पिणीः बृहस्पतिपुण्डास्थानं मुञ्जं स्वग्रन्थतः इति फलोदकेन स्नपयामि फलोदकेन स्नपयामि फलोदकेन स्नपयामि याः फलनीयाश्च पुष्पिणीः फलश्च मुण्डलीकाण्डमुद्रस्य गृहाणि मुद्रस्य गृहाणि अलङ्करणार्थं हरिद्रासुर्णकुङ्कुम विलेपनं